నా యూట్యూబ్ ఛానల్ చూస్తున్న భగవద్ ఆదివార ఉషోదయ శుభాకాంక్షలు ఈరోజు శ్రీ సూర్యనారాయణ యొక్క మంత్రాన్ని పఠిద్దాం సూర్యనారాయణుని అనుగ్రహానికి పాత్రులవుదాం ఈ సూర్యనారాయణ మంత్రాన్ని సూర్యునికి అభిముఖంగా నేర్చుకుని వీలైనన్నిసార్లు జపించడం ద్వారా సూర్యుడి అనుగ్రహం కిరణాల ద్వారా ప్రసరింపజేస్తాడని శాస్త్రవచనం భక్తి శ్రద్ధలతో పఠిస్తే అద్భుతమైన ఫలితం లభిస్తుంది ఓం జపా కుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరిం సర్వపాపగ్నం ప్రణతోస్మి దివాకరం ఓం కుసుమ సంకాశం కశ్యపేయం మహాద్యుతిం तमोरिं सर्वपापज्ञं प्रणतोस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कस्य पेयं महाद्युतिं तमोरिं सर्वपापज्ञं दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं सर्वपापज्ञम् प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कस्य महाद्युतिम् महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कस्य महाद्युतिम् महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं सर्वपापज्ञं दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं सर्वपापज्ञं दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम्. ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् दिवाकरम् ॐ जपाकुसुमसङ्काशं कस्य महाद्युतिम् महाद्युतिं तमोरिं सर्वपापज्ञं दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्येयं महाद्युतिं तमोरिं सर्वपापज्ञं दिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञं प्रणतोस्मिदिवाकरम् ॐ जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापज्ञम् प्रणतोऽस्मि दिवाकरम्